ओं श्री परमात्मने नमः। दशकं 51 अघासुरवध। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतरां समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदेशजेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं व्रजः महर्षयः पुलकधरैः कलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्यविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरोऽन्यरुणधघाय वर्तनीं भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभप्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशति स्पन्नगोदरं क्वथत्तनौ पशुपकुले सवात्सके विदन्निदं त्वमपि विवेशितः प्रभो सुहृज्जनं विशरणमाशु रक्षितुम् गळोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते धृतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्थमास्थितं महासुरप्रभवमहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थले न वृतुरधो जगुत्सुराः सविस्मयः कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवानतनुत भोजनोत्सवं विषाणिकामपि मुरलीं नितम्बके निवेशयन् कवलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजिधत्रिदशगणैर्मुदानुतः सुखाशनं त्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदर्वरैर्जगत्पते मरुत्पुरीनिलयगदात् प्रपाहि मां श्रीहरये नमः। ఈ శ్లోకం తర్వాత భగవద్గీత ధ్యాన శ్లోకాలు 15వ చాప్టర్ చదవాలండి. దశకం 52 బ్రహ్మకృతవత్సాపహరణము. अन्यावतारनिकरेष्वनिरीक्षितं ते भूमातिरेकमभिवीक्ष्य तदाघमोक्षे ब्रह्मा परीक्षितुमनः सपरोक्षभावं निन्येथ वत्सकगणान् प्रवितत्यमायां वत्सानवीक्ष्य विवशे पशुपोत्करे तान् आनेतु काम इव धातृमतानुवर्ती त्वं सामि भुक्तकबलो गतवांस्तदानीं भुक्तां स्थिरोद्धिक्तसरोजभवः कुमारान् वत्सायितस्तदनुगोपगणायितस्त्वं शिक्यादिभाण्डमुरलीगवलादिरूपः प्राग्वद्विहृत्य विपिनेषु चिराय सायं त्वं माययाथ बहुधा व्रजमाययाथ त्वामेव गवलादिमयं दधानो भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः आसादितोऽसि जननीभिरतिप्रहर्षात् जीवं हि कञ्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिं युयुर्न कियतीं वनिताश्च गावः एवं प्रतिक्षणविजृम्भितहर्षभारनिःशेषगोपगणलालितभूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे
प्रादीदृशः प्रतिनवान् मकुटाङ्गदादिभूषाश्चतुर्भुज युजः सजलाम्बुदाभान् प्रत्येकमेव परिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् निमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य धाता मायानिमग्नहृदयो विमुमोहयावत् एको बभूविथ तदा कबलार्थपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नोतवति धातरिधामयाते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिपविभो परिपाहि रोगात् శ్రీహరయే నమః. దశకం 53 ధేనుకాసుర వధ. అతీత్య బాల్యం జగతాం పతే త్వం ఉపేత్య పౌగండవయో మనోజ్ఞం ఉపేక్ష్య వత్సవనముత్సవేన ప్రావర్తథాగో గణపాలనాయాం ఉపక్రమస్యానుగుణైవ సేయం మరుత్పురాధీశ తవ ప్రవృత్తిః గోత్రాపరిత్రాణకృతేవ తీర్ణః తదేవ దేవారభథాస్తదాయత్ కదాపి రామేణ సమం వనాంతే వనశ్రియం వీక్ష్య చరన్ సుఖేన శ్రీరామనామ్నः స్వసఖస్య వాచా మోదాదగాదేనుకకాననం త్వం उत्तालतालीनिवहेत्वदुक्त्या बलेन धूतेऽथ बलेन दोर्भ्यां मृदः करश्चाभ्यपतत्पुरस्तात् फलोत्करोधेनुकदानवोऽपि समुद्यतो धैनुकपालनेऽहं कथं वधं धैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीघनस्त्वं तदीयभृत्यानपि जम्बुकत्वेनोपागतानग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरास्थस्तालेषु खेलन् भगवन्निरास्थः विनिघ्नति त्वय्यथ जम्बुकौघं सनामकत्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यथितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वं सत्यं फलं जातमिहेति हासि बालैः समं तालफलान्यभुक्त्वाः मधुद्रवसृन्ति बृहन्ति तानि फलानि मेदोभरभृन्ति भुक्त्वा तृप्तैश्च दृप्तैर्भवनं पलौघं वहद्भिरागाः खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान्यदद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात् శ్రీహరయే నమః. దశకం 54 కాళియోపాఖ్యానము. त्वत्सेवोत्कःसौभरिर्नाम पूर्वं कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले तार्क्ष्यं साक्षादैक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुधं दृक्षसूनुं मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियः क्ष्वेलदर्पात् सर्पारातेः कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तस्तद्धुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा वीक्षिताः क्ष्वेलवेगात् पक्षिव्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदासीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्दामग्रीष्मभीष्मोष्मतप्ता गोपाला व्यापिबन् क्ष्वेलतोयं नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन्नच्युतत्वं दयार्द्रः प्राप्योपान्तं जीवयामासि तत्राक्
पीयूषाम्भोवर्षिभिः श्रीकटाक्षैः। किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः। दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः। गावैश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात्। द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्च्यन्त्यो मन्दमुद्यन्निनादाः। रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्छा। आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देत्युक्तो गोपैर्नन्दितो वन्दितो भूः। एवं भक्तान्मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगांस्तनोषि। तादृग्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहाधिवास। दशकं 55 कालीयमर्दनम्। अथवारिणि घोरतरं फणिनं प्रतिवारयितुं कृतधीर्भगवन्। द्रुतमारिथधीरगणीपतरुं विषमारुतशोषितपर्णचयम्। अधिरुह्य पदाम्बुरुहेन च तं नवपल्लवतुल्यमनोज्ञरुचा। ह्रदवारिणि दूरतरं न्यपतः परिघूर्णितघोरतरङ्गगणे। भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजला। परिमज्जयति स्म धनुःशतकं तटिनी झटिति स्फुटघोषवती। अथ दिक्षु विधिक्षु परिक्षुभितभ्रमितोदरवारिनिनादभरैः। उदकादुदुगादुरगाधिपतिः त्वदुपान्तमशान्तरुषान्धमनाः। फनशृङ्गसहस्रविनिसृमरज्ज्वलदग्निकणोग्रविशाम्बुधरं पुरतः पणिनं समलोकयथा बहुशृङ्गिणमञ्जनशैलमिव। ज्वलदक्षिपरीक्षद्रदुग्रविशश्वसनोष्मभरः समहाभुजगः। परिदश्य भवन्तमनन्तबलं समवेष्टयदस्फुटचेष्टमहो। अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे। व्रजगेह्यतलेऽप्यनिमित्तशतं समुदीक्ष्यद्गता यमुनां पशुपाः। अखिलेषु विभो भवदीयदशाम् अवलोक्य जिहासुषु जीवभरम्। फणिबन्धनमाशु विमुच्य जवात् उदगं यतः स जुषा भवता। अधिरुह्य ततः फणिराजफणान् ननृते भवतां मृदुपादरुचा। कलशिञ्जितनूपुरमञ्जुमिलत्करकङ्कणसङ्कुलसङ्क्वणितम्। जहृषुः पशुपास्तुतुषुर्मुनयो ववृषुः कुसुमानि सुरेन्द्रगणाः। त्वयि नृत्यति मारुतगेहपते परिपाहि स मां त्वमदान्तगदात्।